राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाय भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली भगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वामुद्गरधारिणी भक्तानन्दकरी देवी बगला परमेश्वरी अष्टोत्तरशतं नाम्नां बगलायास्तु यः पठेत्।